ఇదం ఆకాశవాణ్యిల్లీ కెంద్రం అస్తి సంప్రతి వార్తయంతం వార్త విషయోస్ సంస్కృత భాషా వ్యాకరణం వార్కారోస్తిరాజ భట్రాయ సంస్కృత సంసార प्राचीनतमा परिष्कृता च भाषा अस्ति एषा ज्ञान विज्ञान परिपूर्णा समृद्धा भाषा अस्ति इति शब्दस्य अर्थः संस्कृत इति भवति कापि भाषा विशिष्टा च तदैव महत्त्वपूर्ण चदै भाषाया ज्ञान विज्ञानु विशाल सा भाषा सरला वैज्ञानिक पद्धत अधिगम योग्या चाहिँ भवे यपक्षिण दृश्यते चेද विश्वस मेंनपी विश्वय संस्कृतम ඒव तादृश भाषा भाव्यते ඒ त तथथ्यम विश्वस्य समस्तही आधुनिकही भाषा शास्त्री भी आनुसन्धात्री भेषच स्वीकृतम तथ्य अस्ती अतः ඒवा समस्तस्यापी विश्वस्य संस्कृतम प्र්‍රति अभिरचेही विवर्दिता अस्ती संांस्कृत वाङमएना मानव जीवनस्य

वेदस्य संरक्षणार्थं तस्य वास्तविकम् अर्थं प्रबोधयितुम् एतेषां शास्त्राणां बृहती भूमिका भवति अतः एतेषां गाम्भीर्येण अध्ययनं मननं च कृत्वा मात्र वेदस्य अर्थं तात्पर्यं वा ज्ञातुं शक्यते आयान्तु तत्रादौ संस्कृतव्याकरणस्य विषये चर्चां कुर्मः पदसु प्रकृति प्रत्यय चेसु वर्णलोप आगम वि प्रकृति भन्छ प्रदर्श्य पदस्व सबन्धसम्क्य वाक्याथसम्बन्ध व्याख्यापक शास्त्रम व्याकरण तत्रापि परम्परा नैकाकरण अर्थात् अष्टाध्यायी ग्रन्थ अत्यधिक रूपेण प्रचलित वेदांगत्वेन मान्यः अस्ति एतस्मिन् ग्रंथे अष्ट अध्यायः सन्ति प्रत्येकस्मिन् अध्याये चत्वारः पादाः सन्ति सर्वान् चतुरः अध्यायान् आहत्य द्वात्रिंशत् पादाः भवन्ति तत्रापि समग्रतया चतुस्सहस्र प्रायाणि सूत्राणि सन्ति कात्यायनस्य वार्तिकैः पतञ्जलेः भाष्यद्वारा च अष्टाध्याय्याः विस्तृता समालोचनात्मका व्याख्या विहिता अस्ति. तदनन्तरमेव एतस्य ग्रन्थस्य अत्यधिकं महत्त्वं प्रामाणिकता प्रसारिता अस्ति विश्वस्य विभिन्न भाषा व्याकरणमध्ये संस्कृतभाषायाः पानीनीयव्याकरण अत्यन्त वैज्ञान अस्ति ए मानवतमस्तिष्कलमस् भाषावैज्ञान भाषाशास्त्रिचा उररी व्याकरणस्य शब्दार्थः अस्ति विश्लेषणम् एषः शब्दः वि आङ चेतसर्गद्वय पूर्वक क्रिधा ल्युट प्रत्यय सति रनाकौ सूत्रेण अन् विहिते वि आ क्रि अन् इत्यनेन प्रकारेण निष्पद्यते व्याकरणम् इत्यस्य पर्यायः भवति व्याकृतिः अर्थात् आकृतेः विश्लेषणम् एतद्धि भाषायाः शरीरविज्ञानम् अस्ति अत एव शब्दविद्यात्वेन पदविद्यात्वेन च व्याकरणं प्रसिद्ध्यति एवं प्रकारेण या विद्या भाषायाः शब्दब्रह्मणः स्वरूपस्य अङ्गप्रत्यङ्गानाञ्च विश्लेषणम् शुद्धता अशुद्धता निर्माणविधिप्रभृतीनाम् चिन्तनम् कुर्यात् तदेव व्याकरणम् अभिधीयते उपनिषत्सु एतद् वर्णनम् प्राप्यते यत् सर्वप्रथमम् ब्रह्मणा स्वयमेव निज उपाधिद्वयस्य नामनः रूपस्य च व्याकरणं कृतम् ततश्च ऋषिमहर्षिभिः सम्पूर्णस्य अव्याकृतविश्वस्य नामरूपाणां व्याकरणं कृतम् तदनन्तरं देवानां प्रार्थनाभिः देवराजः इन्द्रः देवगुरोः बृहस्पतेः सहायतया शब्दब्रह्मरूपायाः देवभाषायाः व्याकरणं कृतवान् यथा प्रत्येकमपि प्राणिपदार्थश्च नाम्ना रूपेण च प्रकृत्या पुरुषेण च संश्लिष्टः अस्ति तथैव प्रत्येकमपि वाक्ये पदानां तथा प्रत्येकस्मिन् पदे प्रकृतिप्रत्ययानाम् अध्ययनं विवेकः विश्लेषणं च व्याकरणमस्ति यच्च ऋग्वेदादिसंहितानां पदपाठकालादपि पूर्वमेव प्रारब्धमासीत् स्वयं ऋग्वेदस्य एव भूरिशः एतादृश्यः ऋचाः सन्ति येन ज्ञायते यत् तस्मिन् कालेऽपि भाषायाः विश्लेषणम् व्याकरणम् जायते स्म पाणिनि यास्क प्रभृतिभिः प्रख्यातैः वैयाकरणैः निज पूर्ववर्तिनाम् शाकटायन साकल्य स्फुटायनादीनाम् महर्षिणाम् विंशतिः पञ्चविंशतिः वा वैयाकरणानाम् नामानि सश्रद्धम् सन्ति गृहीतानि शाकटायनस्य एतत्

यत् व्याकरणं तपस्यासु सर्वोत्तमं तपः सर्वविद्यासु पवित्रतमा विद्या अस्ति एतदेव मोक्षार्थं ज्ञानस्य राजमार्गः अस्ति तद्यथा इदमाद्यं पदस्थानं सिद्धिसोपानपर्वणाम् इयं सा मोक्षमाणानाम् अजिम्हा राजपद्धति एताभ्यां महावैयाकरणाभ्यां घोषणा विहिता अस्ति यत् एकस्यापि शब्दस्य सम्यक् ज्ञानेन सम्यक् प्रयोगेण च इह लोके स्वर्गे लोकेच च कामधुक् भवति अनिर्वचनीय आनन्दस्य सिद्धेः च प्राप्तिः भवति शङ्कराचार्येणापि व्याकरणशास्त्रं वेदानाम् अपि वेदः इति अभिस्वीकृतमस्ति वस्तुतः यः शब्दान् सम्यक्तया नैव ज्ञातुं प्रभवति सः किमपि शास्त्रम् उचितरीत्या नैव बोद्धुम् अर्हति यतोहि वेदादयः सर्वाः विद्याः केवलं शब्दमाध्यमेन एव बोद्धुं बोधयितुं च शक्यन्ते मया व्याकरण विषये प्रसिद्धः अत्रैक प्रसंगः उपस्थाप्यते भवतां बोधाय एकः पिता নিজ पुत्रस्य अध्ययन परांगमुखतां viewBox खिन्नो भूत्वा कथयति यत् पुत्र त्वं किमपि शास्त्रं नैव पठसि न च किमपि लिखसि न्यूनात् न्यूनं व्याकरणं तु नूनमेव पठ अन्यथा स्वजनः अर्थात् आत्मीयाः स्वजनः अर्थात् कुक्कुराः सकलम् अर्थात् पूर्णं शकलम् अर्थात् खण्डः तथा सकृत् अर्थात् एकवारं सकृत् अर्थात् विष्ठा इत्येतेषां शब्दानां भेदं कथं ज्ञास्यसि प्रोक्तं च यद्यपि बहुनाधीशे तथापि पठपुत्र व्याकरणम् स्वजनः स्वजनः मा भूत् सकलम् शकलम् तथा अधुना भवन्तः वार्ताः शृण्वन्ति स्म यस्य विषयः आसीत् संस्कृतभाषायाः व्याकरणम् आसीत् युवराजः भट्टराई अनेन साकमेव इयम् वार्ता समाप्यते नमो नमः